नमो भगवते वासुदेवाय। मैत्रेय उवाच सनकाद्या नारदश्च ऋभुर्हंसोरुणिर्यतिः नैते गृहान् ब्रह्मसुता ह्यावसन्नूर्ध्वरेतसः मृषाधर्मस्य भार्यासीद्दम्भं मायाञ्च शत्रुहन् असूतमिथुनं दत्तु निर्वृतिर्जगृहे प्रजः तयोः समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिस्वसा कलिः दुरुक्तौ कलिराधत्तभयं मृत्युञ्च सत्तमां तयोश्च मिथुनं जज्ञे यातनानिरयस्तथा सङ्ग्रहेण मयाख्यातप्रतिसर्गस्तवानघ त्रिश्रुत्वैतत्पुमान् पुण्यं विधुनोत्यात्मनोमलम् अथातः कीर्तये वंशं पुण्यकीर्तेः कुरुद्वः स्वायम्भुवस्यापि मनोर्हरेरंशांशजन्मनः प्रियव्रतोत्तानपादौ शतरूपापतेः सुतौ वासुदेवस्य कलया रक्षायाञ्जगतस्थितौ जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः सुरुचिः प्रेयसी पत्युर्नेतरा यत्सुतो ध्रुवः एकदा सुरुचेः पुत्रमङ्कमारोप्य लालयन् उत्तमन्नारुरुक्षन्तं ध्रुवं राजाभ्यनन्दत तथा चिकीर्षमाणन्तं सपत्न्यास्तनयन् ध्रुवम् सुरुचिः शृण्वतो राज्ञस्येर्ष्यमाहाति गर्विता न वत्स नृपतेर्धिष्ण्यं भवानारोढुमर्हति न गृहीतो मया यत्त्वं कुक्षावपि नृपात्मजः बालोऽसि बतनात्मानमन्यस्त्रीगर्भसंभृतं नूनं वेद भवान् यस्य दुर्लभेऽर्थे मनोरथः तपसाराध्यपुरुषं तस्यैवानुग्रहेण मे गर्भे त्वं साधयात्मानं यदीच्छसि नृपासनम् मैत्रेय उवाच मातुः सपत्न्याः स दुरुक्तिविद्धश्वसन्दृशा दण्डहतो यथा हित्वा मिषन्तं पितरं सन्नवाचं जगाम मातुः प्ररुदन् सकाशम् तन्निश्वसन्तं स्फुरिताधरोष्ठं सुनीतिरुत्सङ्ग उदूह्य बालम् निशम्य तत्पौरमुखान्नितान्तं सा विव्यथे यद्गदितं सपत्न्या सोत्सृज्य धैर्यं विललापशोकदावाग्निना दावलतेव बाला वाक्यं सपत्न्या स्मरते सरोजश्रियादृशा बाष्पकलामुवाह दीर्घं श्वसन्ते वृजिनस्य पारमपश्यते बालकमाह बाला मामङ्गलन्तातपरेषु मंस्था भुङ्क्ते जनो यत्परदुःखदस्तत् सत्यं सुरुच्याभिहितं भवान् मे यद्दुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम् आतिष्ठ तत्तात विमत्सरस्त्वमुक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा यस्याङ्घ्रिपद्मं परिचर्य विश्वविभावनायात्तगुणाभिपत्तेः अजोऽध्यतिष्ठत् खलु पारमेष्ठ्यं पदञ्जितात्मश्वसनाभिवन्द्यम् तथा मनुर्वो भगवान् पितामहो यमेकमत्या पुरुदक्षिणैर्मखैः इष्ट्वाभिपेदे दुरवापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यम् तमेव वत्साश्रयभृत्यवत्सलं मुमुक्षुभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषम् नान्यन्दतः पद्मपलाशलोचनाद्दुःखच्छिदन्ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया सृजेतरैरङ्गभिमृग्यमाणया मैत्रेय उवाच एवं सञ्जल्पितं मातुराकन्यार्थागमं वचः सन्नियम्यात्मनात्मानं निश्चक्रामपितुः पुरात्
नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् स्पृष्ट्वा मूर्धन्यघग्नेन पाणिना प्राह विस्मितः अहो तेजः क्षत्रियाणां मानभङ्गममृष्यताम् बालोऽप्ययं हृदा धत्ते यत्समातुरसद्वचः नारद उवाच नाधुनाप्यवमानन्ते सम्मानं वापि पुत्रक लक्षयामः कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न ह्यसन्तोषहेतवः पुंसो मोहमृते भिन्नायल्लोके निजकर्मभिः परितुष्येत्ततस्तात तावन्मात्रेण पूरुषः दैवोपसादितं यावद्वीक्ष्येश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगेनावरुरुत्ससि यत्प्रसादं स वै पुंसां दुराराध्यो मतो मम मुनयः पदवीं यस्य निस्सङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निवर्ततामेष निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैवविहितं सतेन सुखदुःखयोः आत्मानन्तोषयन् देहि तमसः पारमृच्छति गुणाधिकान्मुदं लिप्सेदनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छेन्न तापैरभिभूयते ध्रुव उवाच सोऽयं शमो भगवता सुखदुःखहतात्मनां दर्शितः कृपया पुंसान् दुर्दर्शोऽस्मद्विधैस्तु यः अथापि मे विनीतस्य क्षात्रं घोरमुपेजुषः सुरुच्या दुर्वचो बाणैर्न भिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं जिगीषोः साधुवर्त्म मे ब्रूह्यस्मत्पितृभिर्ब्रह्मन्नन्यैरप्यनधिष्ठितं नूनं भवान् भगवतो योऽङ्गजः परमेष्ठिनः वितुदन्नटते वीणां हितार्थं जगतोऽर्कवत् मैत्रेय उवाच इत्युदाहृतमाकर्ण्य भगवान् नारदस्तदा प्रीतः प्रत्याहतं बालं सद्वाक्यमनुकम्पया नारद उवाच जनन्याभिहितः पन्थाः सविनिःश्रेयसस्य ते भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकाममोक्षाख्यं य इच्छेच्छ्रेय आत्मनः एकमेव हरेस्तत्र कारणं पादसेवनम् तत्तात गच्छ भद्रन्ते यमुनायास्तटं शुचि पुण्यं मधुवनं यत्र सान्निध्यं नित्यदा हरेः स्नात्वानुसवनं तस्मिन् कालिन्द्याः सलिले शिवे कृत्वोचितानि निवसन्नात्मनः कल्पितासनः प्राणायामेन त्रिवृता प्राणेन्द्रियमनोमलम् शनैर्व्युदस्याभिध्यायेन्मनसा गुरुणा गुरुम् प्रसादाभिमुखं शश्वत्प्रसन्नवदने क्षणम् सुनासं सुभ्रुवं चारुकपोलं सुरसुन्दरम् तरुणं रमणीयाङ्गमरुणोष्ठे क्षणाधरम् प्रणताश्रयणं नृम्णं शरण्यं करुणार्णवम् श्रीवत्साङ्कं घनश्यामं पुरुषं वनमालिनम् शङ्खचक्रगदापद्मैरभिव्यक्तचतुर्भुजम् किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रेवं पीतकौशेयवाससं काञ्चीकलापपर्यस्तं लसत्काञ्चननूपुरम् दर्शनीयतमं शान्तं मनोनयनवर्धनम् पद्भ्यां नखमणिश्रेण्या विलसद्भ्यां समर्चताम् हृत्पद्मकर्णिकाधिष्ण्यमाक्रम्यात्मन्यवस्थितम् स्मयमानमभिध्यायेत् सानुरागावलोकनम् नियतेनैकभूतेन मनसा वरदर्शभम् एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्या परयातोर्णं सम्पन्नं न निवर्तते
जप्यश्च परमो गुह्यः श्रूयतां मे नृपात्मजा यं सप्तरात्रं प्रपठन् पुमान् पश्यति खेचरान्। ॐ नमो भगवते वासुदेवाय। मन्त्रेणानेन देवस्य कुर्याद्द्रव्यमयीं बुधः सपर्यां विविधैर्द्रव्यैर्देशकालविभागवित् सलिलैः शुचिभिर्माल्यैर्वन्यैर्मूलफलादिभिः शस्ताङ्कुरांशुकैश्चार्चेत् तुलस्या प्रियया प्रभुम्। लब्ध्वा द्रव्यमयीमर्चां क्षित्यं वादिषु वार्चयेत् आभृतात्मा मुनिश्चान्तो यतवाङ्मितवन्यभुक् स्वेच्छावतारचरितैरचिन्त्य निजमायया करिष्यत्युत्तमश्लोकस्तध्यायेद्धृदयङ्गमम्। परिचर्या भगवतो यावत्यः पूर्वसेविताः ता मन्त्रहृदयेनैव प्रयुञ्जान्मन्त्रमूर्तये। एवं कायेन मनसा वचसा च मनोगतम् परिचर्यमाणो भगवान् भक्तिमत्परिचर्यया। पुंसाममायिनां सम्यग् भजतां भाववर्धनः श्रेयो दिशत्यभिमतं यद्धर्मादिषु देहिनां। विरक्तश्चेन्द्रियरतो भक्तियोगेन भूयसा तन्निरन्तरभावेन भजेताद्धा विमुक्तये। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितम्। तपोवनं गते तस्मिन् प्रविष्टोऽन्तः पुरं मुनिः अर्हितार्हणको राज्ञा सुखासीन उवाच तम्। नारद उवाच राजन् किं ध्यायसे दीर्घं मुखेन परिशुष्यताम्। किं वा नरिष्यते कामो धर्मो वार्थेन संयुतः। राजोवाच सुतो मे बालको ब्रह्मन् स्त्रैणेनाकरुणात्मना निर्वासितः पञ्चवर्षः सह मात्रा महान् कविः। अप्यनाथं वने ब्रह्मन्मास्मादन्त्यर्भकं वृकाः श्रान्तं शयानं क्षुधितं परिम्लानमुखाम्बुजम्। अहो मे बत दौरात्म्यं स्त्रीजितस्योपधारय योऽङ्कं प्रेम्णारुरुक्षन्तन्नाभ्यनन्दमसत्तमः। नारद उवाच मामाशु च स्वतनयन् देवगुप्तं विशाम्पते तत्प्रभावमविज्ञाय प्रावृङ्क्ते यद्यशो जगत्। सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभुः ऐष्यत्यचिरतो राजन् यशो विपुलजं स्तवा। मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विश्रुत्य जगतीपतिः राजलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत्। तत्राभिषिक्तः प्रजतस्तामुपोष्य विभावरीं समाहितः पर्यचर दृश्यादेशेन पूरुषम्। त्रिरात्रान्ते कपित्थबदराशनः आत्मवृत्त्यनुसारेण मासन्निन्येर्चयन् हरिम्। द्वितीयं च तथा मासं षष्ठेर्भको दिने तृणपर्णादिभिः शीर्णैः कृतान्नोऽभ्यर्चयद्विभुम्। तृतीयं चानजन्मासं नवमे हनि अभक्ष उत्तमश्लोकमुपाधावत्समाधिना। चतुर्थमपि वैमासं द्वादशे हनि वायुभक्षोजितश्वासो ध्यायन् देवमधारयत्। पञ्चमे मास्यनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थौ स्थाणुरिवाचलः। सर्वतो मन आकृष्य हृदि भूतेन्द्रियाशयम् ध्यायन् भगवतो रूपं नाद्राक्षीत् किञ्चनापरम्। आधारं महदादीनां प्रधानपुरुषेश्वरम् ब्रह्मधारयमाणस्य त्रयो लोकाश्च कम्पिरे। यदैकपादेन स पार्थिवार्भकस्तस्थौ तदङ्गुष्ठनिपीडितामही
न नाम तत्रार्धमिभेन्द्रधिष्ठिता तरीव सव्येतरतः पदे पदे तस्मिन्नभिध्यायति विश्वमात्मनो द्वारन्निरुध्यासुमनन्यया धिया लोकानिरुच्छ्वासनिपीडिता भृशंस लोकपालाः शरणं ययुर्हरिम् देवा ऊचुः नैवं विदामो भगवन् प्राणरोधं चराचरस्याखिलसत्त्वधाम्नः विधेहि तन्नो वृजिनाद्विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यम् श्रीभगवानुवाच मा भैष्टबालं तपसो दुरत्ययान्निवर्तयिष्ये प्रतियातस्वधाम यतो हि वः प्राणनिरोध आसेदौत्तानपादिर्मयि सङ्गतात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवचरितेऽष्टमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।